चन्द्रशेखराष्टकं चन्द्रशेखर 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 पाहि मां चन्द्रशेखर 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 रक्ष मां रत्नसानुशरासनं रजताद्रिशृङ्गनिकेतनं शिञ्जनीकृतपन्नगेश्वरमच्युतानलसायकं पञ्चपादपपुष्टगन्धपदाम्बुजद्वयशोभितं भाललोचनजातपावकदग्धमन्मतविग्रहम् भस्मदिग्धकले परं भवनाशनं भवमव्ययं चन्द्रशेखरमाश्रये मम किं करिष्यति वैयमः यमः मत्तवारणमुख्यचर्मकृतोत्तरीयमनोहरं सरोरुहं। देवसिन्धुतरङ्गशीकरसिक्तशुभ्रजटादरं चन्द्रशेखरमाश्रये मम किं करिष्यति वैयमः यक्षराजसखं भगाक्षहरं भुजङ्गविभूषणं शैलराजसुतापरिष्कृतचारुवामले कलेबरं क्षेवनीलगलं परश्वरधारिणं मृगधारिणं चन्द्रशेखरमाश्रये मम किं करिष्यति वैत्यमः कुण्डलीकृतकुण्डलेश्वरकुण्डलं वृषवाहनं नारदादिमुनीश्वरस्तुतवैभवं भुवनेश्वरम् अन्धकान्तकमाश्रितामरपादपं चमनान्तकं चन्द्रशेखरमाश्रये मम किं करिष्यति वैयमः यमः भेषजम्भवरोगिणामखिलापदामपहारिणं दक्षयज्ञविनाशनं त्रिगुणात्मकं त्रिविलोचनं भुक्तिमुक्तिफलप्रदं सकलाघसङ्गनीबर्हणं चन्द्रशेखरमाश्रये मम किं करिष्यति वै भक्तवत्सलमर्चितं निधिमक्षयं हरिदम्बरं सर्वभूतपतिं सोमवारुणभूहुताशन सोमवारुणभूहुताशनसोमपानिखिलाकृतिं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः विश्वसृष्टिविदायिनं पुनरेव पालनतत्परं संहरन्तमपि प्रपञ्चमशेषलोकनिवासिनम् क्रीडयन्तमहर्निशं गणनाथयूतसमन्वितं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः मृत्युभीतमृकण्डुसूनुकृतस्तवं शिवसन्निधौ यत्र कुत्र च यः पटेन्न हि तस्य मृत्युभयं भवेत् पूर्णमायुररोगतामखिलार्थसम्पदमादरं चन्द्रशेखर एव तस्य ददाति मुक्तिमयन्नतः